Okay. Achidram number 7. Atetara aindrah purodashasyat. अतेतर ऐन्द्रः पुरोडाशस्यात् अतेतर ऐन्द्रः पुरोडाशस्यात् अतेतर ऐन्द्रः पुरोडाशस्यात् ரோ கீழே இருக்கு புரோடாசஸ்யாத் இன்னும் கொஞ்சம் ரோ கீழே போலாம் once more Sure. अतेतर ऐन्द्रः पुरोडाशस्यात् अतेतर ऐन्द्रः पुरोडाशस्यात् अतेतर ऐन्द्रः पुरोडाशस्यात् இந்திரியே इन्द्रिये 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 ஒரு கேப் அப்புறம் ஏவாஸ்மை ஏவாஸ்மை சமீச்சி ததாதி एवास्मै समीची ददाति एवास्मै समीची ददाति एवास्मै समीची ददाति अतेत्तर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची दधाति अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति once more अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयो वा ओषधयः पयो वा ओषधयः पयो वा ओषधयः पयः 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 अतेत्तर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची दधाति पयो वा ओषधयः पयः पयः अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे ஃபர்ஸ்ட்லேருந்து இது வரைக்கும் வாங்க अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा नपाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् ஃபர்ஸ்ட்லேருந்து இது வரைக்கும் चलो
अतेतर ऐन्द्रः पुरोडाश स्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् नूरोड चलवा सैव ततः प्रायश्चित्तिः सैव ददः प्रायश्चित्तिः सैव ददः प्रायश्चित्तिः सैव ददः प्रायश्चित्तिः फस्ट लाइन इधर अतेतर ऐन्द्रः पुरोडाश स्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ददः प्रायश्चित्तिः उभयान वा उभयान वा उभयान वा उभयान वा एष देवान् भागधेयेन व्यर्धयति एष देवान् भागधेयेन व्यर्थ एष देव एकळ देव एष देवान् भागधेयेन व्यर्धयति एष देवान् भागधेयेन व्यर्धयति एष देवान् भागधेयेन बागल भागधेये गधेयेन व्यर्धयति भागधेयेन व्यर्धयति भागधेयेन व्यर्धयति एष देवान् भागधेयेन व्यर्धयति एष देवान् भागधेये भाग அது கொஞ்சம் एष देवान् भागधेयेन स्लोवा पोंगो ओके गधेयेन व्यर्धयति एष देवान् भागधेयेन व्यर्धयति एष देवान् भागधेयेन व्यर्धयति उभयान वा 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 एष देवान् भागधेयेन व्यर्धयति फर्स्ट लाइन इधर अतेतर ऐन्द्रः पुरोडाश स्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान वा एष देवान् भागधेयेन व्यर्धयति ஒரே ஒரு கரெக்ஷன் சைவ ததः प्रायश्चित्तिः ரஷ் பண்ணாதீங்க ஸ்லோவா போங்க सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः இன்னொரு தடவை ஃபுல்லா ओके अथेतर ऐन्द्रः पुरोडाश स्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अथोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान वा एष देवान् भागधेयेन व्यर्धयति अतेतर ऐन्द्रः पुरोडाश स्यात्
इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्दयति No, पूर्ण अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्दयति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति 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 यस्योभयगुं हविरार्तिमार्चति यस्योभयगुं हविरार्तिमार्चति यस्योभयगुं हविरार्तिमार्चति यस्योभयगुं हविरार्तिमार्चति In the last two lines, Chet, ye yajamanasya sayan cha pratascha grahamaagachanti yasyo bhayagum havirarti marchati. ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति फुल्ला चलेडो actually In the end line once more. Okay. ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति Fulla. Okay. अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्दयति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति Two more times. अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्दयति ये यजमानस्य सायं च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति
अतेतर ऐन्द्रः पुरोडाशस्यात् इन्द्रिये एवास्मै समीची ददाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् सैव ततः प्रायश्चित्तिः उभयान् वा एष देवान् भागधेयेन व्यर्थयति ये இன்னொரு தடவை அந்த கா கீழே போலாச்சு உபயான் வா एष देवान् भागधेयेन व्यर्थयति ये यजमानस्य सायञ्च प्रातश्च गृहमागच्छन्ति यस्योभयगुं हविरार्तिमार्चति ఓకే ఛిద్రం నంబర్ 8 ఐంద్రం పంచశరావమో ధనన్నిర్వపేత్ ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् 3 more times. Okay. ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् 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 ऐन्द्रं पञ्चशरावमो धनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् ஒரு क्वेश्चन இந்த பிரதமம் வந்து பிரா வந்து புடிச்சு சொல்லணுமா? இல்ல வேண்டாம். அக்னின் தேவதானாம் பிரதமம் யஜேத். ஓகே. அக்னிமுகா अग्निमुखा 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 இந்த காவை இன்னும் கொஞ்சம் அழுத்த முடியுமான்னு பாருங்க. ஏன்னா ரெண்டாவது க இது. ஸோ அக்னிமுகா अग्निमुखा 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 ஒரு கேப். ஏவ தேவதா ஆஃப் प्रीणाति एव देवता आः प्रीणाति एव देवता आः प्रीणाति एव देवता आः प्रीणाति ऐन्द्रं पञ्चशरावमो धनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता आः प्रीणाति ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता आः प्रीणाति ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता आः प्रीणाति अग्निं वा अग्निं वा अग्निं वा अग्निं वा
ஒரு கேப். அன்வன்யா தேவதாः अन्वन्या देवता आह अन्वन्या देवता आह अन्वन्या देवता आह अग्निं वा अन्वन्या देवताः अग्निं वा अन्वन्या देवता आह अग्निं वा अन्वन्या देवता आह अग्निं वा अन्वन्या देवता आह ஃபர்ஸ்ட்ல இருந்து இது வரைக்கும் ஐந்திரம். ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह Once more. ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः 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 ஸ்டார்டிங்ல இருந்து இது வரைக்கும். चलो ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता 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 एवो भयीः प्रीणाति एवो बयेः प्रीणाति एवो बयेः प्रीणाति एवो बयेः प्रीणाति தாக்கு அப்புறம் ஒரு கேப். தா ஏவோ भयीः प्रीणाति ता एवो बयेः प्रीणाति ता एवो बयेः प्रीणाति ता एवो बयेः प्रीणाति நெக்ஸ்ட் லைன் ஆல்ரெடி பண்ணினது தான். பயோவா கேப் ஓஷதயः पयो वा ओषधयः पयो वा ओषधयः पयो वा ओषधयः पयः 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 ஃபர்ஸ்ட்ல இருந்து இது வரைக்கும் வாங்க. ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवो बयेः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे पयसैवास्मै पयो वरुन्धे फर्स्ट लाइन चलो ऐन्द्रं पञ्चशरावमोदनं निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवो बयेः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे
अथोत्तरस्मै हविषे वत्सा न पाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् अतोत्तरस्मै हविषे वत्सा न पाकुर्यात् ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवोभयेः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात्. Two more times. Okay. ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवोभयेः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात्. ऐन्द्रं पञ्चशरावमोदनन्निर्वपेत् अग्निं देवतानां प्रथमं यजेत् अग्निमुखा एव देवता प्रीणाति अग्निं वा अन्वन्या देवता आह इन्द्रमन्वन्याः ता एवोभयेः प्रीणाति पयो वा ओषधयः पयः पयः पयसैवास्मै पयो वरुन्धे अतोत्तरस्मै हविषे वत्सा न पाकुर्यात्. सैव ततः अचिद्रं नंबर 9 सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः अर्धो वा अर्धो वा अर्धो वा अर्धो वा गैप एतस्य यज्ञस्य मीयते एतस्य यज्ञस्य मीयते एतस्य यज्ञस्य मीयते एतस्य यज्ञस्य मीयते अर्धो वा एतस्य यज्ञस्य मीयते अर्धो वा एतस्य यज्ञस्य मीयते अर्धो वा एतस्य यज्ञस्य मीयते. फर्स्ट लाइन सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते. यस्य व्रत्ये हन्पत्न्यनालम्भुका भवति यस्य व्रत्ये हन्पत्न्यनालम्बुका भवति यस्य व्रत्ये हन्पत्न्यनालम्बुका भवति यस्य व्रत्ये हन्पत्न्यनालम्बुका भवति. फर्स्ट लाइन चलो. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालम्बुका भवति सैव ततः प्रायश्चित्तिः अर्धो वा मीयते यस्य व्रत्ये हन्पत्न्यनालम्बुका भवति.
இந்த எஸ்ய ய பிடிச்சு சொல்லுங்க. யஸ்ய வ்ரத்யே ஹன்பத்ஞானாலம் புகா பவதி. இன்னொரு வாட்டி சொல்லவா? அந்த யவை பிடிச்சு சொல்லுங்க. யஸ்ய வ்ரத்யே ஹன்பத்ஞானாலம் புகா பவதி. ஆக்சுவலி மியூட் ஆயிடுத்து. ஃபர்ஸ்ட்ல இருந்து சொல்லவா, சைவதத்துல இருந்து சொல்லவா, ஒரு இந்த லைன் மட்டும் சொல்லவா? ஃபர்ஸ்ட் லைன் வாங்கோ. பட் ஃபர்ஸ்ட் லைன். வ்ரத்யே அந்த ய பிடிச்சு சொல்லுங்க. யஸ் ஓகே வ்ரத்யே ஹன் அப்படி. ஓகே. சைவ ததः பிராயश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति. तामपरुद्ययजेत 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 तामपरुद्ययजेत. ஃபர்ஸ்ட் லைன். ओके. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सर्वेणैव यज्ञेन यजते सर्वेणैव यज्ञेन यजते सर्वेणैव यज्ञेन यजते सर्वेणैव यज्ञेन यजते. फर्स्ट लाइन. ओके. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सर्वेणैव यज्ञेन यजते सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सर्वेणैव यज्ञेन यजते तामिष्ट्वोपह्वयेत तामिष्ठोपह्वयेत तामिष्ठोपह्वयेत तामिष्ठोपह्वयेत. फर्स्ट लाइन. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सर्वेणैव यज्ञेन यजते तामिष्ठोपह्वयेत. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामपरुद्ययजेत. सर्वेणैव यज्ञेन यजते तामिष्ठोपह्वयेत. अमोहमस्मि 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 अमोहमस्मि. सात्वं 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 द्यौरहं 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 द्यौरहं. पृथिवीत्वं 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 पृथिवीत्वं. पृथिवीत्वं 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 पृथिवीत्वं. सामाहं सामाहं सामाहं
सामाहं ऋक्त्वं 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 இங்கேருந்து அமோகமஸ்மி சாத்வம் द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् பிருத்திவீத்வம் அந்த பிரு கீழே போகணும். ஓகே பிருத்திவீத்வம் அது தியௌரம் பண்ணக்கூடாது. தியௌரஹம் எப்படி இருக்கணும்னா அமோகமஸ்மி சாத்வம் தியௌரஹம் பிருத்திவீத்வம் சாமாஹம் ரிக்த்வம். இந்த இம்முன்னு கேட்கறது இல்லையா, அது வந்து பேஸ்டா இருக்கணும். அவசரப்பட்டுன்னு ஓடக்கூடாது. அமோகமஸ்மி சாத்வம் द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम्. அப்படி 3 times. अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम्. இப்போ ஃபர்ஸ்ட்ல இருந்து சைவ ததः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं भुका भवति तामपरुद्य यजेत सर्वेणैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम्. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामवरुत्य यजेत सर्वेणैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्ये हन्पत्न्यनालं बुका भवति तामवरुत्य यजेत सर्वेणैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वम् तावेहि सम्भवाव तावेहि सम्भवाव तावेहि सम्भवाव तावेहि सम्भवाव सहरेतो दधावहै सहरेतो ददावहै सहरेतो ददावहै सहरेतो ददावहै तावेहि सम्भवाव सहरेतो दधावहै तावेहि सम्भवाव सहरेतो ददावहै तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै पुगुंसे पुत्राय वेत्तवै पुगुंसे पुत्राय वेत्तवै पुगुंसे पुत्राय वेत्तवै पुगुंसे पुत्राय वेत्तवै
पुगुंसे पुत्राय वेत्तवै पुगुंसे पुत्राय वेत्तवै तावेहि सम्भवाव सहरेतो दधावहै पुगुंसे पुत्राय वेत्तवै तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै राजस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति இதுலேருந்து சேர்த்துன்னு வாங்கோ तावेहि सम्भवाव सहरेतो दधावहै पुगुंसे पुत्राय वेत्तवै राजस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति अर्ध एवैनामुपह्वयते अर्ध एवैनामुपह्वयते अर्ध एवैनामुपह्वयते अर्ध एवैनामुपह्वयते 2 more times. Okay. अर्ध एवैनामुपह्वयते अर्ध एवैनामुपह्वयते அடுத்தது உங்களுக்கே தெரியும் சைவ ததः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः सैव ततः प्रायश्चित्तिः फर्स्ट लाइन చూడవా सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्येहन्पत्न्यनालं बुका भवति तामवरुत्य यजेत सर्वे नैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वं तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति अर्ध एवैनामुपह्वयते सैव ततः प्रायश्चित्तिः 2 more times. Okay. सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्येहन्पत्न्यनालं बुका भवति तामवरुत्य यजेत सर्वे नैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सात्वं द्यौरहं पृथिवीत्वं सामाहं ऋक्त्वं तावेहि सम्भवाव सहरेतो ददावहै
पुगुंसे पुत्राय वेत्तवै रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति अर्ध एवैनामुपह्वयते सैव ततः प्रायश्चित्तिः अर्धो वा एतस्य यज्ञस्य मीयते यस्य व्रत्येह पत्न्यनालम्बुका भवति तामवरुत्य यजेत सर्वेणैव यज्ञेन यजते तामिष्टोपह्वयेत अमोहमस्मि सा त्वं द्यौरहं पृथिवी त्वं सामाहं ऋक्त्वं तावेहि सम्भवाव सहरेतो ददावहै पुगुंसे पुत्राय वेत्तवै रायस्पोषाय सुप्रजास्त्वाय सुवीर्यायेति अर्ध एवैनामुपह्वयते सैव ततः प्रायश्चित्तिः. Thank you.